आत्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहो श्रीमान् केशवः पुरुषोत्तमः सर्वशर्व शिवस्थाणुं भूतादिर्निरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्य पुष्कराक्षो महासनः अनादिनो दाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्रष्टा सविष्टः सविरो ध्रुवः अग्राह्य शाश्वत कृष्णो लोहिताक्ष प्रगणः प्रभूतस्त्रिकपुर्धाम पवित्रं मङ्गलं परम् ईशान प्राणद प्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञ कृतिरात्मवान् सुरेश शरणं शर्मा विश्वरेता प्रजाभवः अह संवत्सरो व्याल प्रत्यय सर्वदर्शनः अज सर्वेश्वर सिद्ध सिद्धि सर्वादिरच्युतः वृषा कपिर्मेयात्मा सर्वयोग विनिष्कृतः वसुर्वसुमना सत्य समात्मा संवितः समः अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बहुर्विश्वयोनिश्चिश्रवाः अमृत शाश्वतस्थाणु वरारोहो महातपाः सर्वगः सर्वविद्वानो विश्वसेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदविकरिः लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्युगः चतुर्दंष्टश्चतुर्भुजः राजष्णुर्भोजनं भोक्ता सहिष्णुर्जगदाजः अनगो विजयो वेदा विश्वयोनि पुनर्वसुः उपेन्द्रो वामनप्तांशुरमोघश्चितिरुचितः अतीन्द्रः सङ्ग्रहः सर्वो धृतात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशः श्रीमान् महेयात्मा महाधीरः महेश्वासो महीभर्ता श्रीनिवासः सदागतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्मयो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः पद्मनाभः प्रजापतिः अमृत्युः सर्वदर्शिनः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरार्यः गुरुर्गुरुतमो धामः सत्य सत्यपराक्रमः निमिषो निमिष सग्रीवाचस्पतिर्दारणिः अग्रणी ब्राह्मणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा समृद्धः सम्प्रमर्दनः असंवर्तको वह्निधरणीधरः सुप्रसादः प्रसन्नात्मा विश्वविभुः सद्गतः सद्गतः साधुर्जन्तुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टशिष्यशुचिः सिद्धार्थ सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णु वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुरो वसुः नैकरूपो बृहद्रूपः श्रीकृष्णप्रकाशनः ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापनः रुद्राक्षराक्षरो मन्त्रश्चन्द्रांशुर्भास्करच्युतिः अमृतांशुर्भवो भानु शशबिन्दुः सुरेश्वरः औषधं जगतः सेतु सत्यधर्मपराक्रमः भूतभव्य भवनाथ पवन पावनो नरः कामः कामतत्कान्तः कामः कामप्रदः प्रभुः युगादिकृत्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टशिष्टेश्च शिखण्डी नौषो वृषः क्रोधः क्रोधतत्कर्ता विश्वबाहुर्महीधरः अच्युत प्रतित प्राणः प्राणदो वासवानुजः अवामिलिष्टानम् प्रमत्तः प्रतिष्ठितः
स्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुराजेव पुरन्दरः अशोकस्तारणस्तार शूरशौर्यनिधीश्वरः पद्मनिवेक्षणः पद्मनाभो रविन्दाक्ष पद्मगर्भश्रीरभृत् महर्विरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलशरभो भीमा समयज्ञोऽवैर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समिञ्जयः वीक्षरो रोहितो मार्गो हेतुर्दामोदरः महीधरो महाभागो वेगवान् विचाशनः उद्भवक्षोभणो देव श्रीगर्भपरमेश्वरः करणं कारणं कर्ता विकर्ता गहनो भुवः व्यवसायो व्यवस्थान संस्थानस्थानदोर्भवः परमीकरणः रामो विरामो विरतो मार्गो नेयो नयोदयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठ पुरुष प्राण प्राणद प्रणवप्रभुः हिरण्यगर्भश्चतुर्नो व्याप्तो वायुर्दोक्षजः ऋतुसुदर्शनकाल परमेष्टिपरिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्ताणुप्रमाणं बीजमव्ययम् अतो नतो महाकोशो महाभोगो महाजनः अनिर्विघ्नस्तरितो भूधर्मयोगो महामकः नक्षत्रनेमि नक्षत्री क्षमक्षामपनीयनः यज्ञैलो महेजस्य क्रतुसङ्क्रमसदागतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुरत सुमुख सूक्ष्म सुघोष सुखद मनोहरो हितक्रोधो वीरबाहुर्विदारिणः स्वापनस्पर्शो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सी रत्नगर्भो वनेश्वरः धर्मगुद्धर्मधर्मी सतसक्षरमक्षरम् अविज्ञाता सहस्रांशु विधाता प्रबलक्षणः गवस्तिनेमि सत्त्वस्व सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवप्रभुः उत्तरोः पतिर्भोक्ता ज्ञानगम्य पुरातनः शरीरपुत्रभोक्ता कपीन्द्रो भूरिदक्षिणः सोम पुरुजित्पुरुषोत्तमः विनयो जयसत्यसङ्गो दाशार्यः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो हितविक्रमः अम्बोधितिरनन्तात्मा ममोदतिशयोऽन्तकः अजो महारस्वाभाव्यो जितामित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मादिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्विदशाध्यक्षो महाशृङ्गकृताङ्गकृत् महावराहो गोविन्द सुषेण कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रधराधरः वेदास्वाङ्गोजितकृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो रक्ष विश्वराक्षो महामनाः भगवान् बलहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहिष्णुगतिसप्तमः सुधन्वाकण्ठपरशु दारुणो द्रविणप्रदः वाचस्पतिरेयो निजः साम निर्वाणं वेशचं विशत् संन्यासशान्तो निष्ठा शान्तिपरायणम् शुभाङ्ग शान्तिदसृष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः हरिवर्ती निवृतात्मा संक्षेप्ता क्षेमकशिवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमताम्बरः श्रीजशीष श्रीनिवास श्रीनिधि श्रीमभावनः श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः उजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः उदीर्णः सर्वतः चक्षुरनीश शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मानच्युतः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरतः प्रद्युम्नो मितविक्रमः कालनेमिहावीर शौरि शूरजनेश्वरः विलोकात्मा त्रिलोकेश केशव केशिया हरिः कामदेव कामपाल कामी कान्तप्रदागमः
अनिर्देश वपुर्विष्णु नियोनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मा ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाबलिः स्तौर्यस्तव प्रियस्तोत्रम् स्तुतिस्तोतारणप्रियः पूर्णपूर्णइदा पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुमनाहरिः सद्गति सत्ता सद्भूति सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतवासो वासुदेवः सर्वासु निलयो नरः दर्पः दर्परो दुर्धरोतापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्त शतमूर्तिशताननः एकोनैकस्वर्गं किं व्यक्तपदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमशून्यो व्रताशीलजलश्चरः अमानीमानलो मान्यो लोकस्वामी त्रिलोकधृत् सुमेधामेधजो धन्य सत्यमेधारराधरः तेजो वृषो द्युतितरः सर्वशस्त्रप्रदामरः प्रग्रहो निग्रहो वेदो नैकशम्भोदारः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासुरालयः शुभाङ्गो लोकसारङ्गः सुतन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा तदागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महारथो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्द्रः पर्जन्यः पावनो यः अमृताक्षो मृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुरतः सिद्धः शत्रुजितकामनः न्यग्रगौतुम्बरोष्पस्तः चाणुराननिषूदनः सहस्राक्षी सप्तजिह्वा सप्तैहा सप्तवाहनः अमूर्तिजनगोचिन्त्यो भयनाशनः अणुबृहत्पशस्थूलो गुणनिर्गुणवान् अरुतस्वास्य प्राग्नोषो वंशवर्धनः भारतकृतो योगी योगीशः सर्वकामदः आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमैकागमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यधर्मपरायणः अभिप्रायः प्रियार्होधः प्रियप्रीतिवर्धनः विहाय सकतिर्ज्योतिः सुरुचिर्विभुः रविर्विरोचनः सूर्यः सविता रविरोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोग्रजः अनिर्विण्णः सदा महर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलव्ययः स्वस्तिदः स्वस्तिकः स्वस्ति स्वस्ति दक्षिणः हरौ कुण्डली चक्री विक्रमोचितशासनः शब्दातिरः शब्दसः शिशिरः शर्वरीकरः अक्रूरपेशलो दक्षो दक्षिणाक्षमिणाम्बरः विद्वत्तमो वीतवय पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपो अनन्तश्रीजितमन्युर्वयापः चतुरशो कवीरात्मा विदिशो व्यादिशो विशः अनादिर्भुवो लक्ष्मी सुवीर्योजनः जन्मादिर्भीमो भीमपराक्रमः आधारनिरयो दाता पुष्पहासः प्रजागरः ऊर्ध्वगसत्पदाचारः प्राणदः प्रणमर्पणः प्रमाणम् प्राणनिलयः प्राणजीवनः तत्त्वम् तत्त्वविदेकात्मा जन्म मृत्युजराधिकः भूर्भुवस्वस्वरस्तारः सविता प्रतिमामः यज्ञो यज्ञपति यज्ञा यज्ञायो यज्ञवाहनः यज्ञभृद्यज्ञ यज्ञभुग्यज्ञसाधनः यज्ञान्तकृद्यज्ञकुर्यमन्नमन्नादहेव च
आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकीनन्दनः सृष्टा क्षितिशापापनाशनः शङ्खबृन्नन्दकी चक्री शार्ङ्गधन्वागदाधरः रथाङ्गपाणिरक्षोभ्य सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नमः इति वनमाली गदीशाङ्गी शङ्की चक्री च नन्दकी श्रीमान् नारायणो विष्णु वासुदेवो विरक्षतु वनमाली गदीशाङ्गी शङ्की चक्री च नन्दकी श्रीमान् नारायणो विष्णु वासुदेवो विरक्षतु वनमाली गदीशाङ्गी शङ्की चक्री च नन्दकी श्रीमान् नारायणो विष्णु वासुदेवो विरक्षतु श्री वासुदेवो विरक्षतु ॐ नमः इति श्री भीष्म उवाच इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानां हर्षेशेन प्रकीर्तितम् य इदं शृणुयात् नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमद्रेह च मानवः वेदान्तको ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्योदनः शूद्रः शूद्रस्तमाप्नुयात्